श्री गुरुभ्यो नमः। श्री गुरुभ्यो नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। सर्वधर्मान् परित्यज्य। सर्वधर्मान् परित्यज्य। मामेकं शरणं व्रज। मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यः। अहं त्वा सर्वपापेभ्यः। मोक्षयिष्यामि मा शुचः। मोक्षयिष्यामि मा शुचः। य इमं परमं गुह्यं। य इमं परमं गुह्यं। मद्भक्तेष्वभिदास्यति। मद्भक्तेष्वभिदास्यति। भक्तिं मयि परां कृत्वा। भक्तिं मयि परां कृत्वा। मामे वैष्यत्य संशयः। मामे वैष्यत्य संशयः। न च तस्मान् मनुष्येषु। न च तस्मान् मनुष्येषु। कश्चिन्मे प्रियकृत्तमः। कश्चिन्मे प्रियकृत्तमः। भविता न च मे तस्मात्। भविता न च मे तस्मात्। अन्यः प्रियतरो भुवि। अन्यः प्रियतरो भुवि। यत्र योगेश्वरः कृष्णः। यत्र योगेश्वरः कृष्णः। यत्र पार्थो धनुर्धरः। यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूतिः। तत्र श्रीर्विजयो भूतिः। ध्रुवानीतिर्मतिर्मम। ॐ तत्सदिति श्रीमन्महाभारते शतसाहस्रिकायां संहितायां मय्यासिज्ञा श्रीमत्तीर्थपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टाधिकशतश्लोकानि सम्पूर्णम्। श्रीगुरुचरणारविन्दार्पणमस्तु। भगवद्गीता की जय।